Namaste. My name is Sanidhya. I am studying in first standard A section. Today I am going to say 15th chapter, in that some slokas. Yadadityadagam tejo jagadvasayate kilam yachandramasi yacharno tattejo viddimamakam gama visyata bhutani dharayamya samojasa pusnami chausadi sarvaha somo bhuto rasatmakaha aham vaishmadharo bhutva प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्वा स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेह चाहम् द्वाविमौ पुरुषौ लोके षडक्षराक्षर एव च षडक्षराणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः अतोऽस्मिन् लोके वेदे च प्रथितः पुरुषोत्तमः. Thank you.